अथ तृतीयोऽध्यायः भक्ति साधनानि तस्या साधनानि गायन्ति आचार्याः। तत्तु विषयत्यागात् संगत्यागाच्च अध्यावृत्तभजनात् लोकेऽपि भगवद्गुणश्रवणकीर्तनात् मुख्यतस्तु महत्कृपयैव भगवत्कृपालेशाद्वा महत्सङ्गस्तु दुर्लभो अगम्यो अमोघश्च लभ्यतेऽपि तत्कृपयैव तस्मिंस्तज्जने भेदाभावात् तदेव साध्यता तदेव साध्यताम्। दुःसङ्गः सर्वथैव त्याज्यः कामक्रोधमोहस्मृतिभ्रंशबुद्धिनाश कारणत्वात् तरङ्गायिता अपीमे सङ्गात् समुद्रायन्ते। कस्तरति कस्तरति मायाम् यः सङ्गम् त्यजति यो महानुभावं सेवते निर्ममो भवति। यो विदित्तस्थानं सेवते यो लोकबन्धमुन्मूलयति निस्त्रैगुण्यो भवति यो योगक्षेमं त्यजति। यः कर्मफलं त्यजति कर्माणि सन्न्यस्यति ततो निर्द्वन्द्वो भवति। वेदानपि सन्न्यस्यति केवलमविच्छिन्नानुरागं लभते। सतरति सतरति सलोकांस्तरति। इति तृतीयोऽध्यायः।